अस्तु, यथाक्रमं प्रार्थनाश्लोकैः आरभामहे। ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। अस्तु, सर्वेभ्यो स्वागतम्। अस्मिन् वर्गे स्वागतम्। एतावत् पर्यन्तं वयं शत्रे शानजोः विषये एव पठितवन्तः, परन्तु सः एकः मुख्यः अंशः शिक्षा स्तरे, सः एकः मुख्यः अंशः, परन्तु बहवः अपराः अंशाः अन्ये अंशाः अपि सन्ति। इदानीं कांश्चन अन्यान् विषयान् प्रविशामः अद्य तन्यां कक्षायाम्। अस्तु वा? प्रथमं एका कथा आसीत्, शानच् प्रत्ययस्य उपयोगे एका कथा आसीत्, तां कथाम् इदानीं पठामः। सम्यक् अस्ति सा कथा, अतः इदानीं तद् पठामः प्रथमम्। अस्तु, इदानीं मम स्क्रीन् दृश्यते वा? दृश्यते महोदय। अस्तु, सम्यक्। एवं कथा अस्ति। अहं क्रमशः आह्वयामि, भवन्तः वाक्यद्वयं पठन्तु। वाक्यद्वयं पठन्तु, तत्र प्रश्नाः सन्ति चेत् कृपया पृच्छन्तु। यदा वयं पठामः तदा शानजन्त पदानां प्रयोगः कथम् इति चिन्तयन्तु, इति लक्षयन्तु। अस्तु, इदानीं प्रथमम् अद्य हेमा महोदय, भवती कृपया प्रारम्भं करोतु। शीर्षकं पठित्वा वाक्यद्वयं पठतु। आं महोदय। सर्पाणां कुतः कर्णौ न भवतः, एतां लोककथाम् उच्चैः पठत। एकदा भगवान् विष्णुः आदिशेषस्य उपरि शयानः आसीत्। तदा देवर्षिः नारदः विष्णोः स्तुतिं कुर्वाणः तत्र आगतः। अस्तु, अत्र प्रश्नाः सन्ति वा? शयानः इति कस्य धातोः शानजन्तरूपम्? शी शी शेते। अस्तु, कुर्वाणः कृ कृ कृ। उत्तमम्। अस्तु, अग्रिमम्। सुलभानि एव सन्ति वाक्यानि, अतः वयं अग्रे गच्छामः, परन्तु प्रश्नाः सन्ति चेत् कृपया पृच्छन्तु। अस्तु, इदानीम् अग्रिमं मोहिनी महोदय। भगवतः विष्णोः नामस्मरणं श्रुत्वा आदिशेषः स्मयमानः जातः। आनन्देन तस्य शिरः अपि स्वयमेव कम्पमानम् अभवत्। Smayamanah is I don't know what Smayamana means. It is it would be Shanach Pratyaya, but I don't know what it means. Smayamanah means? कोऽपि अन्यः वक्तुं शक्नोति वा?
Smiling. Smiling, yeah? Okay. न न न तत् विस्मयः इति विस्मयः अन्यः उपसर्गसहितं Smile. परन्तु This is- उपसर्गरहितं स्मयते इत्युक्ते स्मैल् स्मयते स्मैल् Smiling. Thank you. आनन्देन तस्य शिरः अपि स्वयमेव कम्पमानम् अभवत्. Kampate, so kampamanam is again shanach pratyaya. It was trembling with actually happiness. Trembling, not shaking, probably. Shaking. अस्तु कम्पमानं किं कम्पमानम् अस्ति शिरः. शिरः कम्पमानम् अस्ति शिरः इति नपुंसकलिङ्गं पदम् अस्तु अग्रिमम् शिरः नपुंसकलिङ्गः अतः एव कम्पमानम् इति अस्ति पुल्लिङ्गे अस्ति चेत् कम्पमानः इति भवति प्रश्नः अत्र कुर्वाणः इति अस्ति कुर्वन् इत्युक्ते शत्रञ्च रूपं कुर्वाणः किं महोदय शानचन्तरूपम् अस्तु कृ धातुः उभयपदी अस्ति आत्मने पदे अपि रूपाणि सन्ति परस्मैपदे अपि रूपाणि सन्ति करोति इति परस्मै पदरूपं कुरुते इति आत्मनेपदरूपं वस्तुतः शानच् शानच् प्रत्यये मान इति प्रत्ययः अस्ति किल अत्र नास्ति आम् अत्र कुरुते कुर्वाते इति द्विवचनरूपं भवति वयं पूर्वमेव दृष्टवन्तः सर्वदा मकारस्य आगमः नास्ति इति शानच् इत्यत्र वस्तुतः आन इत्येव योज्यते परन्तु कदापि मान अपि योज्यते अत्र शयानः इति पश्यतु शयानः तत्रापि मकारः नास्ति कुर्वाणः इत्यत्रापि मकारः नास्ति अत्र वयं एकं नियमं दृष्टवन्तः सः नियमः कः इत्युक्ते इदानीं कृ धातुमेव पश्यामः कृ डुक्रिन् अत्र रूपाणि एवं भवन्ति करोति कुरुतः कुर्वन्ति अस्माकं नियमः कः इत्युक्ते शानच् प्रत्ययस्य रूपाणां निर्णयनार्थं वयं द्विवचन लट्लकारस्य द्विवचनरूपं किम् इति पश्यामः तत्र एते इत्यनेन समाप्यते चेत् मकारस्य आगमः अस्ति इदानीं लभते लभेते इति अस्ति एते इति अस्ति अतः लभमानः अथवा लभमानम् इति रूपं परन्तु अत्र आते इति अस्ति कुर्वाते अतः मकारस्य आगमनं नास्ति कुर्वा नः इत्येव धन्यवादः महोदय अहं विस्मृतवती क्षम्यतां धन्यवादः चिन्ता नास्ति एकः प्रश्नः अस्ति हैवर् जी स्मयमानः what is the like dhatu for that स्मि इति धातुः एकनिमिषम् स्मि महोदय अनिष्टध्वनिः आगच्छति अनिष्टध्वनिः आगच्छति नेक्स्ट् धातु एकनिमिषम् अहं किं करोमि अत्र एकनिमिषं कृपया प्रतीक्षां कुर्वन्तु अस्तु आम् स्मि इति धातुः स्मि धातुः स्मयते
स्मयते स्मयेते अतः स्मयमानः इति तस्य शानचन्तरुतम् अस्तु वा इदानीम् अग्रे कः वेङ्कटरामन् महोदय भवान् कृपया अग्रे नयतु आदिशेषस्य शिरः कम्पनेन तदुपरि विद्यमाना पृथिवी अपि कंपमाना जाता स्वल्पकष्टमेव अस्ति आदिशेषस्य शिरः अग्रिमभागम् अपि पठामि एतेन भीता भूदेवी विष्णोः समीपम् आगच्छत् आदिशेषस्य शिरः कम्पमानेन तत् उपरि विद्यमाना पृथिवी अपि पृथिवी अर्थः भूमि सत्यं विद्यमाना विद्यमान तिष्ठति अर्थः विद्यमाना यत् अस्ति पृथिवी अपि वर्तमाना कंपमाना जाता वर्तमाना पृथिवी स्त्रीलिङ्गे अस्ति महोदय सत्यं पृथिवी स्त्रीलिङ्गे एतेन भीता भूदेवी विष्णोः समीपम् आगच्छत् प्रथमम् एतस्य अर्थः अवगतः वा वाक्यद्वयस्य अर्थः अवगतः वा आदिशेषस्य शिरः कम्पमानेन तत् उपरि विद्यमाना पृथिवी अपि the earth was also shaking that आदिशेषस्य शिरः कम्पमाने the head the shaking head of the earth was also shaking. Etena Pita, because of that, Bhudevi, Vishnu Savipam, she came near Vishnu. She came near Vishnu. अत्र आदिशेषस्य शिरः कम्पमानेन इति एकमेव पदमस्ति क्षम्यतां कम्पनेन अत्र शिरः इति प्रातिपदिकं इव अस्ति शिरस् इति प्रातिपदिकं परन्तु तथा अस्ति शिरः कम्पनेन इति अस्ति एक समासपदमस्ति महोदय समस्तपदमस्ति अस्तु आदिशेषस्य शिरः अस्ति शिरः कम्पते तेन तस्मात् तदुपरि तत् इत्युक्ते शिरः शिरसः उपरि पृथिवी अपि अस्ति सा पृथिवी अपि कम्पमाना जाता शिरः उपरि या पृथिवी अस्ति सा पृथिवी अपि कम्पमाना जाता विद्यमाना इत्युक्ते वर्तमाना प्रेसेंट द प्रेसेंट पृथिवी that was there इति अर्थः एतेन भूदेवी भीता अभवत् तदर्थं सा विष्णोः समीपं गतवती इति अर्थः अस्तु उत्तमम् अग्रिमं वाक्यद्वयं नरेश महोदय भवान् कृपया पठतु भगवन्तं नमस्कृत्य
कुर्वाणा सा अवदत् भगवन् आदिशेषस्य उपरि एवं भवान् शयानः अस्ति अहमपि एतस्य उपरि आसीना अस्मि अत्र नमस्कुर्वाणा तत् शानच् रूपं भवति स्त्रीलिङ्गे नमस्कुर्वाणा भगवान् आदिशेषस्य उपरि एवं भवान् शयानः शयानः पुनः शानच् रूपः अस्ति पुल्लिङ्गे अहमपि एतस्य उपरि आसीना अस्मि आसीना स्त्रीलिङ्ग शानच् रूपम् अस्ति कस्य धातोः इति जानाति वा आसीना इत्यस्य कः अर्थः अस्ति आसते उत्तमम् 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 अत्र अस् इति धातुः नास्ति अस्ति इति तस्मात् नास्ति अत्र आस्ते इति आस् इति धातुः अस्ति आस् उपवेशने उपवेशनम् इत्येव अर्थः उपविशति उपविशन्ति इति इत्यस्मिन् अर्थे आस्ते इति धातुः तस्य शानचन्तरूपम् आसीना इति आसीना इति स्त्रीलिङ्गरूपम् अस्तु अस्तु अत्र भवति महोदय शिरः नपुंसकलिङ्गे शिरः किं अभवत् शिरं it should be shiram right न but शिरः एव शिरः प्रथम विभक्ति एकवचनं शिरः अस्ति शिरः शिरसि शिरांसि शिरः शिरसि शिरांसि मनस् इति पदस्य इव एकनिमिषं मोहिनी महोदय तस्याः प्रश्नं पूर्णं करोतु कृपया भवती किमपि अन्यत् पृच्छति वा no this only this because I was thinking shira like would be like akaranta pullinga sorry my mistake न यथा राम महोदयः उक्तवान् मनस् इति शब्दः अस्ति किल तथा मनः मनसि मनांसि तथा शिरः शिरसि शिरांसि नपुंसकलिङ्गे द्वितीया विभक्त्यामपि शिरः एव न तु शिरम् I see okay महोदय समस्तपदे साधारणतया प्रातिपदिकम् अस्ति किल प्रातिपदिकम् अस्ति सर्वदा तथा नास्ति इदानीं माता पितरौ इति वदामः चेत् तत्र मातृ इत्येव प्रातिपदिकं वयं मातृपितरौ इति न वदामः किल कदापि एवं नास्ति अस्तु oh thank you so I was thinking other way that's why thank you अस्तु इदानीम् एतस्य अर्थः भगवन्तं नमस्कुर्वाणा भूदेवी अवदत् हे भगवन् आदिशेषस्य उपरि पृथिवी अस्ति परन्तु भवान् अपि शयानः अस्ति आदिशेषस्य उपरि भवान् अपि शयानः अस्ति अहमपि तत्र उपविशन्ती अस्मि आदिशेषस्य उपरि आसीना अस्मि इति सा वदति उत्तमम् अग्रे गच्छामः इदानीम् अनुराधा महोदय भवत्याः क्रमः भवतः दर्शनाय आगतः नारदः यदा भवन्तं स्तौति तदा तत् श्रुत्वा सन्तुष्टस्य एतस्य शिरः कम्पमानं भवति तेन तदुपरि वर्तमानं जगत् अपि कम्पमानं भवति
when Narada praised you, the Adisheshasya Shiraha shaked. Tena tadupari vartamanam jagat api kampamanam bhavati. The world also shaked because it was sitting on top of Adishesha. Uttama. So Kampamanam is again Shiraha Visheshanam. Vartamanam is Tena Tadupari Vartamanam Jagat. Yeah, Jagat Vishesham. Api Kampamanam Abhavat. Again, same. For Jagat only, that is the Visheshanam. Yeah, Dvitiya Vibhakti. Jagat Pratama Vibhakti eva. Jagat Kampamanam bhavati. Kaha Kampamanam bhavati अथवा किम Kampamanam bhavati? Jagat Kampamanam bhavati. Okay. Tena tadupari vartamanam jagat. Irundu kondirukira jagat kampamanam bhavati. Okay. सत्यं. अत्र एकः प्रश्नः स्तौति इति भवती पूर्वं दृष्टवती स्यात् भवती स्तौति first time I'm seeing. I mean, not that I know much, but आम् प्रायः वयं सर्वे तत् न दृष्टवन्तः स्तौति इत्युक्ते भजते इति तादृशः एव अर्थः प्रेसेस् स्तौति अत्र स्तोत्रम् इति वयं वदामः किल तादृशः शब्दः एतस्मात् धातोः एव निष्पन्नः भवति स्तौति स्तुवन्ति तथा स्तुति also उत्तमं स्तु इति धातुः ष्टुङ् इति धातुः परन्तु स्तु इत्येव मूलभूतरूपम् Shanach will be stauna. अस्तु अत्र उभयपदी अस्ति No, not Shanach, Shatra. Staun it will be, no? Or Staveen. न स्तुवन् इति भवति तत्र Oh, sorry, yeah. We have to see the Bahuvachanam. Okay. आम् स्तुवन्ति स्तुवन् तत्र कुत्र बहुत्र आगच्छति तत्र सहस्रनाम मध्ये स्तुवन्नित्यं स्तुवन्नित्यम् उत्तमं स्तुवन्नित्यम् अपि च तत्र अस्तु मया विस्मृतं परन्तु बहुत्र आगच्छति सुब्रह्मण्यभुजङ्गं तत्रापि स्तुवन्तो भवन्तम् इति आगच्छति तत्रापि स्तुवन्तः इति शत्रन्तरूपमेव अस्तु उत्तमम् अग्रिमं धन्यवादः महोदय इदानीं राम महोदय भवतः क्रमः एतावत् पर्यन्तम् अर्थः अवगम्यते किल अर्थेषु प्रश्नाः सन्ति चेत् कृपया पृच्छन्तु अतः सर्वेषां जीविनां कष्टं भवति भवान् एव एतस्याः समस्यायाः परिहारं करोतु इति तत्र कुत्रापि शानच् प्रयोगं नास्ति जीविनाम् इति पदस्य इति पदं नूतनं पदम् इति जीवानां नास्ति जीविनाम् इति अत्र प्रायः जीविन् इति जीविनो जीवनः सत्यं जीविन् विद्यार्थिन्निव विद्यार्थिनां जीविनां तथा रूपाणि सन्ति जीवी विद्यार्थी तथा अस्तु वाक्यद्वयं सुलभमेव भवान् इतोपि एकं वाक्यं पठतु महोदय क्षम्यताम् एकः प्रश्नः अत्र वयं सर्वदा दृष्टामः षष्ठीविभक्ति बहुवचने दीर्घं भवति अत्र वि नाम अस्ति कोऽपि
कोऽपि कारणमस्ति वा? आम् आम्, सर्वदा तथा दीर्घः न भवति। तत्र सूत्राणि सन्ति, सुबन्तप्रकरणम् इत्यत्र सूत्राणि सन्ति यैः अत्र अपवादः अस्ति। दीर्घषष्ठी बहुवचने दीर्घः न भवति इति। अस्तु, धन्यवादः। अत्र अस्तु, तस्मिन् विषये अग्रे वयं पश्यामः। इदानीम् इतोपि वदामि चेत् भ्रमः जायते। अस्तु। एवं विद्यमानायाः भूदेव्याः वचनं श्रुत्वा विष्णुः चिन्तामग्नः जातः। अत्र किद्यमानायाः किद्यते किद्यमाना इति स्त्रीलिङ्गपदस्य शानचरूपम् अस्ति अत्र। भूदेवी वदति सर्वे जीवी भूलोके निवसन्ति, तेषां कष्टः जातः। अतः एतस्य व्यवहारस्य परिहारं किम् इति त्वमेव वदतु इति उक्तवती। तदनन्तरं विष्णुः तस्याः वचनं श्रुत्वा तस्य भूदेव्याः केदनस्य परिहारं किं वदामि इति चिन्तामग्नः जातः। उत्तमम् उत्तमं। किद् इत्यस्य कः अर्थः? वरीड् सैड् इत्यपि अर्थः। अस्तु। चिन्तामग्नः इत्युक्ते चिन्तायां मग्नः। मग्नः इत्युक्ते immersed in worry तथा। अस्तु, thought इत्यपि। अस्तु, उत्तमं, धन्यवादः राम महोदय। अग्रे सूर्या महोदय, भवती कृपया। यतः मम स्तुतितुम् अकुर्वाणः अत्रापि एकं वाक्यमस्ति। सर्वदा मां भजमानं नारदं मम स्तुतिं न करोतु इति वक्तुं न शक्नोमि। यतः मम स्तुतितुम् अकुर्वाणः सः क्षणमपि न जीवति इति चिन्त्य सः नारदेन सह एव समालोचनम् अकरोत्। भज धातु भजमानं द्वितीय भक्ति पुल्लिङ्गः शब्दः। नारदस्य विशेषणं भजमानं नारदं अहं न इति वक्तुं न शक्नोमि। मम नारदम् अथवा नारदः मां नारदं मां च भूलोक मनुष्याः श्रोतुं करोति। न, भूलोके तत्र अस्मिन् वाक्ये कः प्रसङ्गः? भूलोकम् इति नास्ति किल? कीदृशमनुष्याः भजमानं भजमानं नारदं कः अर्थः?
मां भजमानं नारदं मम स्तुतिं मा करोतु न करोतु इति अहं वक्तुं न शक्नोमि। अहं मां भजमानं नारदं एवं वक्तुं न शक्नोमि इति। मम स्तुतितुम् अकुर्वाणः कृ धातु पुल्लिङ्ग एकवचनं प्रथमाविभक्ति सः सः विशेषणं चिन्तामग्नः आसीत् श्रीकृष्णः तत्कारणात् सः नारदेन सह आलोचनं कर्तुम् अकरोत्। अस्तु अस्तु उत्तमं धन्यवादः। प्रश्नाः सन्ति चेत् यदा कदापि प्रष्टुम् अर्हन्ति। अस्तु अहम् अग्रे गच्छामि। शारदा महोदय। The meaning of samalochanam is discussion. Discussion. Charcha iti chintayatu. Samasya is also problem. Samasya problem. Satyam. Ante tau nirnitavantau yat adiseshasya shravana shaktihi nashaniya iti. Adiseshah yada etam vishayam ajanat tada sah vrisham akidhyata. So ante tau nirnita, so they decided to destroy the hearing capacity of Adisesha. So this knowing this, Adisesha, he became very sad. Vrisham akidhyata. अत्र अजानात् इत्यस्य पदस्य विवरणं किम्? अजानात् लङ् जानात् अजानात् उत्तमं लङ् फार्म् akidhyata became very sad. No shana shatru form, no shana form. वृषम् इत्युक्ते Agree? Brisham. Very much. Very much. Very much. Satyam. Avyayam. Satyam. Avyayam. Astu. Dhanyawadaः शारदा महोदय. अस्तु इतोपि एकं पठतु तर्हि। विष्णुं प्रार्थयमानः सः अवदत्, भगवन्, भवतः नाम अश्रुत्वा अहं निमेषमपि जीवितुं नैव शक्नोमि। कृपया मां तस्मात् भाग्यात् गकार ओके भाग्यात् वञ्चितं मा करोतु इति. So Vishnu Pratyamanaha Saha Vadati prayed to Vishnu, Bhagavan Bhavatah Nama Ashrutva Aham Nimisha, I can't live even a minute without without hearing your Nama. So Kripaya Mam Tasmat Bhagyat Vanchitam Ma Karotu. So don't deprive me from this bhagyam of सत्यं धन्यवादः. अग्रे गच्छामः. प्रश्नाः सन्ति चेत् कृपया पृच्छन्तु, परन्तु सुलभानि वाक्यानि इत्येव चिन्तयामि. वञ्चितम् इस् deprive. अत्र cheated इत्यपि अर्थः अस्ति.
Do not cheat me out of this. Tatapi artha asti. यतः इत्युक्ते अपि because यतः यत् यतः एकः प्रश्नः अस्ति हैवत् महोदय. Like in English, how would you say, like if you also practice it, the meaning kind of like say prarthayamanah saha means like if we can say that in English also, maybe it will help us, like, you know, like we are using it as an adjective. I know that, but this is where I have a problem is like, you know, so maybe we can practice that also a little bit, like trying to. So this will be present tense because it is Shanaj. Prarthayamanah is the one who is praying. How would you say that in English? He who was praying to Vishnu said. What or who is? Astu. Atra prarthayamanah avadat. Praying to Vishnu, he said. Praying to Vishnu, he said. Praying to Vishnu, he said. He who. That is how. He who was praying to Vishnu said. Who was praying to Vishnu said Deva. Angla Bhasha. Was praying. It would still be was praying to Vishnu. Was. Yataha atra avadat iti asti. Avadat iti. Avadat bhutakalam darshayati. Satyam. As one who is praying to Vishnu, he said. Okay. Tatapi vaktum shaknamah. Satyam. One question. Bhutakalam and present tense, both we have the same. Only for Bhavishyakala we have different Shanaj pratyaya. Is it? No. Tata nasti. Vastutaha, the same Shanaj pratyaya can signify Bhuta, Vartamana, Bhavishyat, anything. It takes samakalikatvam. Tadeva aham uktavan. It occurs at the same time as the kriya padam. So avada. Parantu Gamishyamanaha, Karishyamanaha karma. Like that you have for Bhavishyakala. You don't have anything like that for the past tense, isn't it? Tata nasti. But there's a subtle difference. The Karishyamanaha is Bhavishyat relative to the Kriya Padam. Parantu atrapi aham vaktum shaknami prarthayamanah saha vakshyati. Gamishyate. Saha gamishyati. Ityukte gamana kriya, prarthana kriya. Dvayamapi ekasmineva samaye kriyamanastaha tata. Okay. It's a very subtle difference, but don't worry about it. Does that mean we can use both? Or does that mean we can use both? Arthabhedah asti. Prayah vayam kakshayaha ante etasya charcham kurmah. Vastutah bhavishyat. Before we go, I'm sorry. So the way we are applying it is we are using the main verb to kind of see at that time whatever the main verb is, while that is happening, this is happening simultaneously. Satya. Thank you. One basic question. This Vishnu is in Dvitiya, no? Should be in Dvitiya. Yes, Prarthayamana is the Visheshanam of Saha. No, who is he praying to? Vishnu Prarthayamana. Vishnu Prarthayamana. So the object of his Prarthana was Vishnu, right? Okay. I was like Vishnum Avadat. Now, what is Vishnum Avadat? I dropped off the Prarthayamana Saha. Okay. Sorry. Saha Avadat. Satyam. Okay. Idanim Parameshwaran Mahodaya Bhavan. तस्य दुःखं मन्यमाना देवी लक्ष्मी एवम् अवदत्. तत्र मन्यमाना इति शानच् प्रयोगः स्त्रीलिङ्गे, मन्यते इति लट् रूपं, लट् प्रकाररूपं,
एवम् अवदत् इतः परं भूलोके विष्णुस्तुतिः अधिका भविष्यति तदा भूमौ किञ्चित् चलनं दृश्यते तदा भवान् विष्णुस्तुतेः अनुभवं स्पर्शज्ञानद्वारा ज्ञातुं प्रभवति अधुना भवान् यत् कर्णाभ्यां शृणोति यत् इतः परं स्पर्शद्वारा ज्ञातुं प्रभवति इति इतः एकः शब्दः अस्ति मन्यमाना शानच् प्रयोगः अन्य शब्दः नास्ति परन्तु अर्थः कः अर्थः कः इति तस्य श्रवणशक्तिः नष्टः अतः कथं शृणोति इति लक्ष्मीदेवी वदति भूलोके विष्णुस्तुतिः अधिकः भवति भूलोके पृथ्वीलोके विष्णुस्तुतिः अधिका भवति स्तुतिः स्त्रीलिङ्गः अतः अधिका इति विशेषणं भविष्यति किञ्चित् यदा भूमौ किञ्चित् चलनं दृश्यते तदा भवान् विष्णुस्तुतेः अनुभवं स्पर्शज्ञानद्वारा ज्ञातुं प्रभवति न शृणोति परन्तु स्पर्शज्ञानमस्ति तस्य तो स्पर्शज्ञानद्वारा सा ज्ञातुं शक्नोति इति अहं चिन्तयामि आम् प्रभवति इत्युक्ते शक्नोति अर्हति पारयति अस्तु अधुना भवान् यत् कर्णाभ्यां शृणोति तद् इतः परं स्पर्शनद्वारा ज्ञातुं प्रभवति कर्णस्य कर्णयोः श्रवणशक्ति नष्टः अतः स्पर्शनद्वारा ज्ञातुं शक्नोति इति वरं ददाति लक्ष्मीदेवी उत्तमम् उत्तमम् अस्तु प्रश्नाः अत्र तर्हि तस्य किञ्चित् चलनं नास्ति चेत् तत् बृहत् शब्दमपि न श्रोतुं शक्नोति वा? I think that's true of snakes. They don't have. They can't. Astu. आम् सत्यम् उत्तमः प्रश्नः आम्. What is the meaning of that sentence? That second sentence? Yada bhumau kinchit chalanam drishyate. When there is shaking in the bhumi, then you can hear Vishnu's stuti through your touch, through the skin. Is that the meaning? Satyam. What I don't understand the meaning of the sentence in this context. Snakes cannot hear. They only hear sound through vibrations. They feel the vibrations, and that's how they know. And I think this is the story for how that came about. Oh, okay. But why would it relate to the Kampanam in the Bhumi? Because it's from the vibrations. It's from the vibration, the movement of the... So, see, he says, no, there will be a lot of Vishnu Stuti. When the Vishnu Stuti happens, there will be a lot of movement, Kampanam. So that you will know through your touch. Like Shabda Sparsha Rupa Rasa Gandha Panchendriyas. Like that, he will lose the Shabda Indriya, but Sparsha Indriya will take over. Will take over that work. Yeah, okay. Now I got that. But still the problem will remain. He will again try to Kampamana, right? Maybe he'll have to be still because he has to feel the earth, right? He has to feel the earth. So he has to be still. That makes sense. Relative motion na bhavet. Relative motion. Okay. Thank you. See, he accepted that offer. Adisheshaha tat Ankya Karot. So once it's a gentleman's agreement. So he accepted it and he will follow it. Okay. Astu.
आम् आदिशेषः तद् अङ्ग्यकरोत् अङ्गीकृतवान् तदा आरभ्य सर्पाणां कर्णौ न भवतः इति। अस्तु, इदानीं वयं नूतनम् एकं विषयं पश्यामः। नूतनं विषयं अहम् आङ्ग्लभाषायाम् एकं वाक्यं वदामि, लिखामि, तस्य अर्थः कः इति भवन्तः वदन्तु। इदानीम् अहं लिखामि। इति एवं डोंट पुल माई लेग इति एकं वाक्यं वदामि, तस्य कः अर्थः एकः वदतु, कः वा का जानाति एतस्य कः अर्थः इति। Don't make fun of me. Don't betray me like that. Don't make fun of me. मा उपहासयतु। Don't make मा यथा शैलजा महोदया उक्तवती, मा उपहसतु तथा वक्तुं शक्नुमः। अस्तु, इतोपि एकं वदामि। किम् एवम् एतस्य कः अर्थः? Come to the point. Come to the point directly. Come to the point. Come to the point. Don't beat around the bush इति। इदानीं वयं पश्यामः, अत्र पुल माई लेग इति अस्ति। साक्षात् तस्य अर्थः तु कस्यापि पादस्य आकर्षणं करोति इति साक्षात् अर्थः, परन्तु सः अर्थः अत्र न अभिप्रेतः। सः that is not the intended meaning of this sentence. अत्रापि पश्यामः, don't beat around the bush। इदानीं गुञ्जा अस्ति, idioms, गुञ्जा इत्युक्ते बुश्, गुञ्जा अस्ति, गुञ्जां परितः वयं ताडयामः इति नास्ति। तथा साक्षात् अर्थः भवितुम् अर्हति, परन्तु तथा नास्ति। Don't beat around the bush does not literally mean do not beat around the bush. तथा नास्ति। तत्र अन्यः अर्थः तस्य अस्ति। एतादृशानाम् उपयोगानां नाम अस्ति इडियम्स् अथवा मैक्सिम्स् इति आङ्ग्लभाषायां वयं वदामः। तादृश उपयोगाः संस्कृते अपि बहवः सन्ति। संस्कृते अपि बहवः सन्ति। संस्कृते कथम् इत्युक्ते एकः सामान्यः किं प्रसङ्गः भवति, some commonly occurring, some well known theme इति भवति, तद् इडियम रूपेण प्रयुञ्ज्महे इति। अस्तु, अहम् एकम् उदाहरणं ददामि, तेन स्पष्टम् अवगम्यते। एतस्य एव नाम संस्कृते यत् वयम् आङ्ग्लभाषायाम् इडियम्स् अथवा मैक्सिम्स् इति वदामः, संस्कृतभाषायां न्यायाः इति उच्यन्ते। लौकिकन्यायाः इति उच्यते। लौकिकन्यायाः इत्युक्ते इडियम्स् अथवा मैक्सिम्स् एव। एकम् अहम् इदानीं वदामि। अस्ति एकः न्यायः, प्रायः भवन्तः पूर्वमेव एतत् जानीयुः। अहम् इदानीं वदामि। अत्र काकतालीय न्यायः इति अस्ति, अथवा काकतालीयम् इति। भवन्तः भवत्सु कोऽपि एतद् पूर्वमेव अपश्यत् वा? हाँ महोदय। अस्तु, एकनिमिषम्। अन्यः कोऽपि?
Something to They didn't see the but. Astu, We astu. used to say in Tamil. No, no. Tamil also we have. Like that. Yes. Satyam, satyam. Satyam. Tadeva, tadeva. Idanim. हस्तामलकन्यायम्. आम् उत्तमम्. एकनिमिषम्. अत्र एकनिमिषम् अहं वक्ष्यामि. अत्र इदानीं साक्षात् अर्थम् अवगच्छामः. लेट् अस् लुक् एट् द लिटरल् मीनिङ्ग्. काकः, काकः वयं जानीमः, क्रो इति अर्थः. तालः, इदानीम् अस्तु तालम् इति चिन्तयामि. तालः वस्तुतः तस्य शब्दस्य बहवो अर्थाः सन्ति, परन्तु अस्मिन् सन्दर्भे तालः इति लाक् इत्यपि अस्ति, परन्तु अस्मिन् सन्दर्भे अत्र तालः एव. अत्र पश्यन्तु, पाम् ट्री, पाम् ट्री इति अर्थः. पाम् ट्री इति अर्थः. इदानीं क्रो पाम् ट्री इत्यनयोः कः सम्बन्धः, कः सम्बन्धः इत्यनयोः इत्युक्ते अस्मिन्, क्षम्यताम्, अस्मिन् प्रसङ्गे एकः काकः डयते, डयमानः अस्ति एकः काकः. सः काकः तालवृक्षस्य उपरि उपविशति. तालवृक्षस्य उपरि आस्ते सः काकः. यदा काकः वृक्षस्य उपरि उपविशति तदा वृक्षात् एकं फलं पतति. तदा वृक्षात् एकं फलं पतति. तस्मिन्नेव समये यदा काकः उपविशति तदा फलमपि पतति. इदानीं क्रियाद्वयम् अस्ति. प्रथमा क्रिया अस्ति काकः वृक्षस्य उपरि उपविशति. द्वितीया क्रिया अस्ति फलं पतति, तालवृक्षात् एकं फलं पतति इति. अनयोः सम्बन्धः नास्ति. अत्र काकः उपविशति अतः एव फलं पतति इति कारणक्रियाभावः नास्ति. There is no cause-effect relationship between karya-karana-bhavah ityanayoho nasti. There is no causal relationship between the crow sitting on the tree and the phalam falling from the tree. So, yate Angla bhashayam vayam coincidental iti vadamah kila. कोइन्सिडेंटल इति वदामः. अत्र क्रियाद्वयं प्रचलति, क्रियाद्वयं भवति, परन्तु एकस्याः क्रियायाः कारणेन एव अन्या क्रिया प्रवृत्ता इति नास्ति. क्रियाद्वयं किं स्वातन्त्र्यरूपेण प्रचलति इति अर्थः. अतः यदा वयं संस्कृतभाषायां कोइन्सिडेंटल इति वक्तुम् इच्छामः, एवं काकतालीयन्यायः इत्यस्य उपयोगेन वक्तुं शक्नुमः इति. इदानीं वयं कानिचन उदाहरणानि अपि पश्यामः, तर्हि स्पष्टं भवति कथम् एतस्य प्रयोगः वाक्ये भवति इति. परन्तु तस्मात् पूर्वं वयं शिक्षापुस्तके एतस्मिन् विषये किं लिखितमस्ति इति वयं पठामः. इदानीं प्रिया महोदये, भवती एतद् पठतु अत्र यत् लिखितम्. There are some popular maxims in Sanskrit language. Appropriate use of these adds charm to speech. In this series, we will give 2 maxims in each lesson of Siksha. Kakataliya Nyayah. When any 2 events occur together by chance, it is Kakataliya occurrence. A crow sits on a palm tree. Immediately, a palm leaf branch breaks loose and falls down.
The two events, although unrelated, occur simultaneously. In such happenings, this maxim is quoted. अस्तु वा एतत् स्पष्टं किल अस्तु अत्र अहं फलम् इति उक्तवान् परन्तु अत्र पाम् लीफ् इति अथवा ब्राञ्च् इति दत्तमस्ति द्वयमपि समानमेव तत्र एतस्मिन् प्रसङ्गे तस्य किं भेदं न कारयति whether it is a leaf that falls or a fruit that falls अथवा शाखा पतति तथा भेदः नास्ति परन्तु बेसिक् सिचुएशन् प्रसङ्गः एवम् अस्ति अत्र प्रश्नाः सन्ति वा एतावत् पर्यन्तं परीक्षायां संस्कृतेन एव लेखनीयं किल महोदय आङ्ग्लभाषया लेखितुं शक्नुमः वा उत्तमः प्रश्नः कांश्चन अस्तु केषाञ्चन प्रश्नानाम् उत्तरम् आङ्ग्लभाषायाम् अपि लेखितुं शक्नुमः तत्र प्रश्नपत्रे एव लिख्यते संस्कृतेन एव उत्तराणि लिखन्तु इति केषुचन प्रश्नेषु दृश्यते अन्येषु राइट इन इंग्लिश अथवा संस्कृतम् अथवा लैंग्वेज ऑफ योर चॉइस इति भवति किन्तु पुस्तके इदानीम् आङ्ग्लभाषया एव व्याख्यानं दत्तमस्ति किल पुस्तकात् एव अहम् एतत् स्वीकृतवान् अतः प्रश्नपत्रिकायां संस्कृतेन लिखतु इति भविष्यति वा न वा प्रायः नास्ति प्रायः यदि भवती संस्कृतेन लेखितुम् इच्छति तदा कर्तुं शक्नोति एव तत्र भ्रमः नास्ति तत् कर्तुं शक्नोति एव परन्तु एतादृशानां प्रश्नानां कृते यूस् इंग्लिश और संस्कृतं तथा विकल्पः भवति निश्चयेन it is not like you have to reproduce the exact sentence so you can write in your own words whether in English or Sanskritam अस्तु धन्यवादः प्रादेशिकभाषायाम् अपि लेखितुं शक्नुमः परन्तु सः यस्मिन् केन्द्रे वयं लिखामः तस्य केन्द्रस्य प्रादेशिकभाषामेव उपयुञ्ज्महे if we write in Coimbatore Sthanam for instance we can only use Tamil but if we write in there is a choice in the form they ask for which language you want to go. Oh evam va in the form yeah it's there choice is there English or I think in that form I think only Tamil was there I'm not sure yeah that is the choice they can write in English or in Sanskrit or because any native language and Sanskrit together. These books are available I think in Tamil also as well as Kannada also I think these books are available in those languages. Satyam. वस्तुतः बहुषु भाषासु सन्ति अस्माकं सन्दीप महोदयः एकवारं मराठी भाषायाम् एव दर्शितवान् पुस्तकम् इदानीं चैनीस् भाषायाम् अपि लभते इति मन्ये एवं वा चैनीस् भाषा अहं पठितवती oh that's great बहु उत्तमम् अस्तु वस्तुतः अहमपि तत्र दूरदर्शन द्वारा किं भवति संस्कृतवार्ताः इति प्रचार्यन्ते किल दूरदर्शनेन पूर्वं प्रतिदिनम् आसीत् इदानीमपि प्रतिदिनम् अस्ति इति चिन्तयामि परन्तु रविवासरेषु किञ्चित् विस्ताररूपेण अर्धघण्टां यावत् संस्कृतवार्ताः संस्कृतेन इति प्रचलति तस्मिन् एकवारम् अहं दृष्टवान् यूट्यूब् मध्ये अपि अस्ति अहं लिङ्क् प्रेषयामि एका चीनदेशीया छात्रा अस्माकं संस्कृत कस्मिंश्चित् विश्वविद्यालये छात्रा आसीत् सा स्पष्टं सुलभतया संस्कृतेन सर्वं वदति
मेधामिच्छिका अहं चिन्तयामि सा जपान् Philippines, I think. एवं Is she वा from अस्तु Philippines or Japan? I don't know. Japan, I thought. Japan. Maybe जपान् इति Japan. अहं चिन्तयामि आम् Yeah, her eyes look like she's from Japan. Yeah. अस्तु अस्तु इदानीं कथम् एतस्य प्रयोगः वाक्येषु इति पश्यामः कथम् एतस्य प्रयोगः वाक्येषु अस्तु अत्र शैलजा महोदय भवती एतत् पठतु एवं काकतालीयत्वेन जातपरिचयः हरिः मम जीवने प्रधानपात्रं वहेत् इति तदा अहं न ऊहितवान् आसम्। अस्तु एतद् वाक्यं एकस्याः कथायाः स्वीकृतम् अस्ति प्रसङ्गः अस्ति एकः अमेरिकादेशं गच्छति प्रथमवारं सः गच्छति तत्र विमानस्थाने हरिः नाम एकः तत्र तिष्ठति यः प्रथमवारं अमेरिकादेशम् आगतवान् सः कथमपि किं करणीयम् इति सः तस्य ज्ञानं नास्ति सः न जानाति तत्र विमानस्थाने हरिः इति तत्र कोऽपि अन्यः एकः नरः आसीत् तस्य समीपे सः गच्छति सः पृच्छति अस्तु अहं कथं फोन् करोमि अहं कथम् आह्वानं करोमि इति सः पृच्छति इति सम्भाषणसन्देशस्य एका कथा अस्ति अत्र एवं एषः प्रसङ्गः तद् ज्ञात्वा अत्र अस्मिन् वाक्ये काकतालीयम् इत्यस्य उपयोगं वयं स्पष्टम् अवगन्तुं शक्नुमः एवं काकतालीयत्वेन जातपरिचयः हरिः कोइन्सिडेंटली इंट्रोड्यूस्ड हरिः मम जीवने पात्रं वहेत् he becomes an important part of my life इति किमपि भवति अनन्तरं परन्तु अत्र एवं काकतालीयत्वेन जातपरिचयः कोइन्सिडेंटली इंट्रोड्यूस्ड हरिः इति अत्र भवन्तः अवगन्तुं शक्नुवन्ति वा उदाहरणे तादृशं तृतीया कारणं हेतु भूत्वा एव भवति वा महोदय काकतालीयन्यायः सर्वदा तृतीयारूपेण एव वाक्ये उपयोगं कुर्मः वा न न न न इतोपि उदाहरणानि सन्ति तत्र भिन्नेषु अथवा भिन्नेषु भिन्नासु विभक्तिषु प्रयुज्यते इदानीं वयं पश्यामः परन्तु अत्र हेतोर्तृतीया इति अहं चिन्तितवती अतः काकतालीयम् अपि हेतु भवति वा तादृशं हेतु भवति वा कारणं नास्ति अत्र क्रियाविशेषणम् इव इति चिन्तयामः अहं सन्तोषेण जीवामि तथा अस्ति किल तथा अत्र काकतालीयत्वेन जातपरिचयः इत्युक्ते तृतीया विभक्ति अड्वर्ब् तृतीया विभक्त्याः उपयोगे भावतृतीया इति एकः उपयोगः अस्ति किल तादृशः प्रयोगः इति अहं चिन्तयामि काकतालीयत्वं कोइन्सिडेन्स् काकतालीयत्वं Hello, Mahodaya. Can we say that somebody does a job and incidentally something happens, but this man gets the credit, though it was never intended by this man, he gets a credit. So we can say that for nothing, this intention was not to do that job, but he gets a credit. सत्यं सत्यं तस्मिन्नपि सन्दर्भे काकतालीयम् इत्यस्य प्रयोगः उचितः एव सम्यक्
वस्तुतः अत्र आम् इतोपि सन्ति उदाहरणानि सन्ति वयं पठामः परन्तु यत् भवान् वदति तत् सम्यक् एव इदानीं द्वितीयम् उदाहरणम् अस्तु प्रथमम् एतस्मिन् उदाहरणे प्रश्नाः सन्ति वा भवन्तः स्पष्टम् अवगच्छन्ति वा न अवगच्छामि न अवगच्छति वा अस्तु अत्र प्रायः कथां पठन्ति चेत् सम्यक् अवगच्छन्ति परन्तु अत्र there is someone coincidentally in the airport at the same time अतः he is coincidentally introduced एवं काकतालीयत्वेन जातपरिचयः सः इति he becomes an important part of my life whom I met coincidentally तथा अर्थः परन्तु अस्तु द्वितीयम् उदाहरणं पश्यामः प्रायः स्पष्टं भवति इतोपि स्पष्टं भवति भाग्या महोदय भवती एतद् पठतु ज्येष्ठाः प्रणम्याः ननु ननु इत्युक्ते किं महोदय किल खलु कश्चन युवकः मार्गे गच्छन् आसीत् तदवसरे पादस्खलनात् सः भूमौ अपतत् काकतालीयन्यायेन तत् पतनम् आसीत् कस्यचित् रासभस्य पुरतः एव कस्यचित् रासभस्य रासभः इत्युक्ते रासभः इत्युक्ते डाङ्की किल गर्दभः ओके ओके काकतालीयन्यायेन तत् पततम् आसीत् पतनम् आसीत् कस्यचित् रासभस्य पुरतः एव ओके सो ही फेल इन फ्रंट ऑफ somebody's donkey some donkey कस्यचित् front of some donkey oh yeah kasya okay puratah okay कस्यचित् रासभस्य पुरतः okay in front of a donkey इतोपि सम्पूर्णं पठतु समीपे काचित् युवतिः आसीत् सा सोपहासम् अवदत् अग्रजस्य पुरतः साष्टाङ्गप्रणामाः कृताः किं साधु कृतम् so she's one young girl was there nearby and she ridiculed saying you have prostrated in front of your old elder or elder I guess right agraja sadhu kritam you did a good thing tada yuvakah am भ्रातृजाये ज्येष्ठाः प्रणम्याः एव ननु इति उक्त्वा तामपि नमस्कृतवान् so saying he said भ्रातृजाये meaning sibling right brother's wife iti oh भ्रातृजाये no brothers कोऽपि जानाति वा भ्रातृजायः brothers is only wife only brother's wife brother's wife okay so ज्येष्ठाः प्रणम्याः एव ननु so he says yes elders are always worthy of prostrating to ityuktva so he prostrated to her as well अस्तु meaning that she is the wife of that donkey सत्यं अत्र काकतालीयम् इत्यस्य प्रयोगं पश्यन्तु भाग्यमहोदय भवती एव किञ्चित् विवरणं करोतु किमर्थम् अत्र unexpectedly coincidentally when he fell in front of a donkey सः पादस्खलनात्
भूमौ अपतत् स्खलनम् इत्युक्ते किं Slipped, is it? स्लिप् Faltering. स्लिप् फाल्टरिङ्ग् करेक्ट् पादस्खलनात् सः पतति Bhumau fell on भूमौ the ground. पतति काकतालीयत्वेन अथवा काकतालीयन्यायेन तत् पतनं कस्यचित् रासवस्य पुरतः आसीत् इति coincidentally his fall was in front of a monkey क्षम्यतां donkey इति अर्थः अत्र काकतालीयम् इत्यस्य प्रयोगं स्पष्टं ज्ञातं किल अवगतम् महोदय वेङ्कटरामन् महोदय अत्रापि काकतालीयन्यायेन इति तृतीया एव अस्ति काकतालीयन्यायेन इति तृतीया अस्ति Yeah, I think whenever you say प्रायः coincidentally इति वदामः किल तत्र when it's an adverb probably. then it's an adverb सत्यं महोदय हस्तामलक इव स्पष्टं I'm saying we are understanding it very clearly. Like Hastamalaka. अस्तु अस्तु Malaka, it has no connection with this Kakataliyanayam, I think. एतद् वाक्यं हस्तामलक इव स्पष्टम्. This is हेमा महोदय दयायाः कृते. कृष्णः usage प्रणम्याः कोऽपि वक्तुं शक्नोति वा yeah, it's a bahuvachana, right? Yeah. प्रणमे योग्य worthy of प्रणमे योग्य प्रणम्य गन्तव्यं like गन्तव्यं तव्यतनीय like that. It is also like that only. प्रणन्तव्यः तथा तत्र यत् ण्यत् इति प्रत्ययद्वयम् अस्ति तव्यतनीयर् इत्यनयोः अर्थे एव तस्य प्रयोगः अपि अस्ति ज्ञेयं ज्ञातव्यं पेयं पातव्यं तथा प्रणम्यम् अथवा प्रणम्यः इति प्रणन्तव्यः that which should be worshipped worthy of worship इति अपि वक्तुं शक्नोमि गेयं गीता नाम सहस्रं देयं दीनजनाय च वित्तं भजगोविन्दं सत्यं तथैव तथैव thank you. And Sashtanga Pranamaha, that also is in Bahuvachanam. No? Satyam. Need not be, no? किमर्थं न अत्र बहुवचने एव only once, right? But Sashtanga, eight limbs arti. Oh, evam, asta. Ashtanga pranama, when you say, 8 limbs are touching the ground. Okay. That is how you make sa ashtanga. Okay. Okay, so it is always in bahuvachana then? Sashtanga, it's never Sashtanga pranamaha? Aham na janami. प्रणामः प्रायः सः पादस्खलनात् न पुनः कृतवान् Probably that could be. He fell down multiple times. Oh, he has to get up, right? Okay, he got up and slipped. The more we read, the more we tend to dissect all the words and see what. Satyameva. Atra, when you say someone dies, Samskrite, tasya pranaha jataha iti vayam vadamah. He loses his breath in plural. See, we have the pancha pranas. Pancha pranaha santi. Ataha all the pranas are going out of the body. Sarve pranaha gataha iti te vadanti. Tatha eva atrapi pranamaha ashtangaha santi. Ataha तथा बहुवचने अस्ति इति प्रायः भवति धन्यवादः अस्तु तृतीयम् उदाहरणं तादृशमेव
परन्तु शैलजा महोदयायाः कृते अत्र तृतीया विभक्त्यां नास्ति, एतदपि वयं पठामः। अस्तु शैलजा महोदय, भवती एव पठतु एतत्। एतासु घटनासु यत् प्रवृत्तं तत्तु काकतालीयमेव स्यादपि अहं तु न जाने। अस्तु, एतत् एषः प्रयोगः अपि एकस्मात् किम् एकस्याः कथायाः एव स्वीकृतं। एतासु घटनासु यत् प्रवृत्तं, वाट् हेपेण्ड्, कथायाः अन्तिमं वाक्यम् एतत्। देयर इस् अ सीरीस् ऑफ सेवरल घटनास् और इवेंट्स हैपनिंग। एतासु घटनासु यत् प्रवृत्तं तत्तु काकतालीयम् एव स्यात्। इट् मे बी कोइन्सिडेंटल, अहं तु न जाने। Coincidence, right? Here it is coincidence, तालीयम्। Coincidence, आम् आम्, तत्तु काकतालीयम् एव स्यात्। इट् कुड बी कोइन्सिडेंस। अतः काकतालीयं काकतालीयत्वेन काकतालीयन्यायेन तथा काकतालीयं कैन इवन बी एन ऑब्जेक्टिव। तथा बहवः प्रयोगाः सन्ति, भवन्तः अपि द्रष्टुं शक्नुवन्ति। सो one very nice way is यत् अहं कृतवान्, सम्भाषणसन्देश.in इति गच्छामः चेत् तत्र अन्वेषणं कर्तुं एकः उपायः अस्ति। तत्र गत्वा कथमस्ति अन्वेषणम्, आर्कैव्स् अन्वेषणम्, अत्र भवन्तः उट्टङ्कनं कुर्वन्तु। काकतालीय इति अन्विष्य तत्र यत्र कुत्रापि तस्य प्रयोगः अस्ति। इदानीं वयम् अत्र गच्छामः। किमपि अहम् एतद् किम् इति न जानामि, परन्तु अत्र गत्वा तस्य प्रयोगः प्रासङ्गे दृश्यते, प्रासङ्गेन सह दृश्यते। यू कैन सी इट इन कॉन्टेक्स्ट। पश्यन्तु, सम्यक् तस्मिन् समये एव काकतालीयत्वेन कापि पद्मा मम जीवनं प्रविष्टवती इति। कोइन्सिडेंटली she came into my life, तथा। एतादृश प्रयोगान् द्रष्टुम् अर्हन्ति। अस्तु, इदानीं पुनः गच्छामः। अस्तु, इदानीं वेङ्कटरामन् महोदय, भवान् अवगच्छति वा अथवा इतोपि सन्देहाः सन्ति वा? पुनः पुनः पठनीयं, अवगन्तुम्। आम् आम्, यथा अहम् अत्र उदाहृतवान्, भवान् अपि अत्र गत्वा अन्वेषणं कर्तुं शक्नोति। अन्विष्य अत्र बहूनि उदाहरणानि सन्ति। you can see how it is used in context. So अत्र बहु उपयोगाय भवति। अस्तु, महोदय, भवान् पाठस्य आरम्भे आङ्ग्लभाषायाम् उक्तवान् डोंट पुल माय लेग। तत्र what is the similarity between that and Kakataliya? The similarity is the literal meaning. There is something beyond the literal meaning. Then in pull my leg iti, it doesn't mean someone is actually pulling the leg. Tata Kakataliya Nyayaha does not literally mean there is a crow and there is a palm tree. Tata avagamanam ma bhavatu iti. An idiom is where you may see words, but they actually mean something different in context. अस्तु, एतद् समाप्तम्। इतोपि एकम् अहं कर्तुम् इष्टवान्। प्रायः वयम् अग्रिमे वर्गे पठामः, परन्तु भवत्सु
जिज्ञासाम् उत्पादयितुम् अहम् एतद् इदानीं वदामि। एषा एका प्रहेलिका अस्ति। प्रहेलिका का इति भवन्तः जानन्ति। प्रहेलिका यत्र समस्या दत्ता अस्ति, वयम् ऊहां कर्तुं रिडल् पज़ल् किमपि। उत्तमम्। इदानीं शारदा महोदय, भवती एतद् पठतु, प्रहेलिकां पठतु। प्रायेण नीचलोकस्य कः करोति इह गर्वताम् आदौ वर्णद्वयं दत्वा ब्रूहि ते वनवासिनः। अस्तु, एतस्य अर्थः एतत् सर्वं वयम् अग्रिमवर्गे द्रक्ष्यामः, परन्तु भवन्तः एतत् दृष्ट्वा चिन्तयन्तु किम् एतस्याः प्रहेलिकायाः कः अर्थः, अपि च तस्य उत्तरं किं भवितुम् अर्हति इत्यपि चिन्तयन्तु। अहं क्लू रूपेण एकं वदामि, तदपि भवन्तः प्रायः जानन्ति, अहं न जानामि। इदानीं प्रातिपदिकम् इति वयं दृष्टवन्तः। व्याकरणे प्रातिपदिकम् इति अस्ति। तत्र मूलभूतरूपम् अस्ति, नामपदानां मूलभूतरूपम् अस्ति। इदानीं रामः इत्यस्य प्रातिपदिकम् अस्ति राम इति। इट् इस् अ ग्रामेटिकल् कान्सेप्ट्। तत्र वयं प्रत्येकं प्रातिपदिकं एकेन अक्षरेण समाप्यते। वयं वदामः रामशब्दः अकारेण समाप्यते, सो विसे अकारान्तः रामशब्दः इति वयं वदामः। तथा राम इति अकारान्तः शब्दः। अकारः यस्य शब्दस्य अन्ते अस्ति सः अकारान्तः इति। सीता इति आकारान्तः शब्दः अस्ति। तथा इकारान्तः शब्दः कः? एकम् उदाहरणं वदन्तु। हरि, हरिः इत्यस्य प्रातिपदिकं हरि। तथा ईकारान्त, दीर्घ ईकारान्त शब्दस्य एकम् उदाहरणं नदी। नदी, नदी इति वयं जानीमः। उकारान्तः विष्णु, गुरु, विष्णु। अस्तु, दीर्घ उकारः धेनु, वधु। I thought Vadhu is U. Yeah, Vadhu is U. Vadhu is Ukaranta. Strilinga, right? Ukaranta. Strilinga. Ukaranta. Rikarantah shabdah. Matru. Matra. Samyak. Matra iti. Astu. इदानीं प्रश्नः अस्ति, भवन्तः उत्तरं जानन्ति चेत् कृपया इदानीं मा वदन्तु, अग्रिमवर्गे वदन्तु। भवन्तः ऐकारान्तम् एकं शब्दं जानन्ति वा इति चिन्तय, एकं प्रातिपदिकं जानन्ति वा इति चिन्तयन्तु। गै इति धातुः अस्ति किल? गै धातु अस्ति, गायति। गै न, तत् गै इति अस्ति किल? गै ओ न वा? गायति, गै, ओ गै, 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 परन्तु एषः धातुः अस्ति। अहं नामपदं पृच्छामि। नामपदम् इत्युक्ते प्रातिपदिकं, प्रातिपदिकं पृच्छामि। किञ्चित् चिन्तयन्तु।
अहम् इदानीं न वदामि, भवन्तः प्रायः अन्वेष्टुम् अर्हन्ति। अस्तु, एतद् अग्रिमवर्गे वयं पश्यामः। एतद् किम् अहं वदामि इत्युक्ते, एतस्य अपि च अत्र प्रहेलिकायाः सम्बन्धः अस्ति। अहं किम् इति अग्रिमवर्गे वक्ष्यामि। अस्तु। एका प्रार्थना महोदय, मुद्रं यूट्यूब् मध्ये आरोपयतु। अहं दृष्ट्वा एकं सर्वं लिखामि। एवं वा? अस्तु अस्तु, अहं झटिति करोमि, निश्चयेन करोमि। अस्तु अस्तु, अद्य वयं समापयामः। कक्षायाः अनन्तरं अवशिष्टान् प्रश्नान् वयं पश्यामः। इदानीं मङ्गलश्लोकं वदामि। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ओम, श्री गुरुभ्यो नमः। हरिः ओम। अस्तु, सर्वेभ्यो धन्यवादाः। शुभरात्रिः अथवा शुभदिनम्। धन्यवादाः। धन्यवादः। अस्तु, कस्यापि प्रश्नः आसीत्, अहम् इदानीं विस्मरामि। एकः प्रश्नः महोदय. This is from the previous class. I didn't attend, so I was trying to catch up on the recording. The charanti shabdaha, there was a sentence with charanti. Charantihi, like, you know, like the exercise that we were doing. Charantihi, this was Shatrant Padam, which we had to use in a sentence. So the sentence, the Charantihi, the way I interpreted it is Ikaranta Dvivachana Dvitiya Vibhakti Bahuvachana. Whereas the sentence that was said in the class is Charantihi Dhenu Pashyami. Is it Charantihi Dhenavaha or Charantihi Dhenu? अत्र यत् भवती वदति तद् सम्यक्। चरन्तीः इति द्वितीया विभक्तेः बहुवचनरूपं। धेनु शब्दस्य द्वितीया विभक्ति बहुवचनरूपं किम्? धेनवः, I thought. धेनुः। धेनवः प्रथमा विभक्त्याः बहुवचनरूपम्। अत्र वयं पश्यामः। अत्र धेनुं धेनु धेनुः। धेनुः. Okay, I'm sorry. Oh, okay, that's what my mistake was. I thought it was Prathama Vibhakti. Yeah, I mean, like, I thought the Dvitiya Bahuvachana was Dhenavaha also. For Dhenu. धेनुः अहं पश्यामि। अहम् इति प्रथमा विभक्त्याम् अस्ति। अहं किं पश्यामि? अहं धेनुः पश्यामि। अहं कीदृशीः धेनुः पश्यामि? अहं चरन्तीः धेनुः पश्यामि इति। And another question I had was, like we had words like Pashyadbhyaha or Gachadbhyaha. For them, they could be in either Chaturthi or Panchami Vibhakti. But in exam, if they ask, do we write both the sentences or do we have a choice upon which one we interpret it as? अस्माकं विकल्पः एव, अस्माकं विवक्षा। वयं चतुर्थी विभक्त्यामपि स्वीकृत्य लेखितुं शक्नुमः, पञ्चमी विभक्त्यामपि लेखितुं शक्नुमः। अस्माकमेव विकल्पः तत्र।
Those are the two questions I had. उत्तमम् उत्तमम् अस्तु अन्येषां कोऽपि प्रश्नः अस्ति वा नो चेत् अद्य समापयामः अस्तु अग्रिमे सप्ताहे मिलामः धन्यवादाः धन्यवादः